सूर्यं गिराज्ञान गोतीर्थं विरालं महाकालकालं कृपालं गुणागार संसार पारं नतो कृष्णारादृशङ्काशगौरं गम्भीरं मनोभूतकोटिप्रभासी शरीरं पुरन्मौलिकलोलिकाल चलत कुण्डलं धूर्षनेत्रं विशालं रसनानं नीलकण्ठं मृगाधीचर्माम्बरं मुण्डमालं प्रियं शङ्करं सर्वनाथं प्रचण्डं प्रकर्षं प्रगल्भं परेशम् अखण्डम् अजं भानुकोटिप्रकाशं त्रयशूलनिर्मूलनं शूलपाणि भजेऽहं भवानीपतिं भावगम्यं कलादि कल्याणकल्पान्तकारी सदा सच्चिदानन्द बाबा न जानामि योगं जपं नैव पूजा नतोऽहं सदा सर्वदा शम्भुतुभ्यं जराजन्म दुःखो घतातप्यमानं प्रभुपायापन् नमामीश शम्भो प्रभुपायापन् नमामि रुद्राष्टकमिदं स्तोत्रम् तेषां शम्भो प्रसीदते બાબુએ આખું રુદ્રાષ્ટકમ તુલસીદાસ રચિત કારણ કે આ યાદ રાખવું એટલું અઘરું છે ક્યારેક ગાવાનો આવો અવસર મળતો હોય એટલે બાબુએ આમાં સાથ પુરાવી દીધો એટલે રુદ્રાષ્ટકમ આજે આખું આંગણા ઉપર થઈ ગયું.